नमस्ते अस्तु भगवन्विश्वेश्वराय महादेवाय कालाग्नि, त्रिपुरान्तकायत्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नभो हिरण्यवाहवेशे नान्ये दिशाम् च पतयेन नमो नमो वृक्षेभ्यो हरिगेशेभ्यः पशूनाम् पतये नमो नमः सस्पिञ्जराय द्विषीमते पथीनां पतये नमो नमो विं व्याधिनेन्नाम् पतयेन भो नमो हरिगेशायोपवीतिने पुष्टानाम् पतयेन भो नमो भवस्य हेत्यै जगताम् म्पयेन नमो नमो रुद्राजा तदा विने क्षेत्राणां पतये नो नमस्तु